शूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृत्रिं वसानं वरेण्यं जटाजूटमध्ये स्फुरद्वङ्गवारिं महादेवमेकं स्मरामि स्मरारिं महेशं सुरेशं सुरारातिनाशं विभुं विश्वनाथं विभूत्याङ्गभूषं विरूपाक्षमिन्द्वर्कवहिनीत्रिनेत्रं सदानन्दमीडे प्रभु पञ्चवक्त्रं गिरीशं गणेशं गले नीलवर्णं गजेन्द्रादिरूढं गुणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानीकलत्रं भजे पञ्चवक्त्रं शिवाकान्तशम्भो शशाङ्कार्धमौले महेशानशूलिन् जटाजूटधारिन् त्वमेको जगद्व्यापको विश्वरूपः प्रसीद प्रसीद प्रभु पूर्णरूपं परात्मानमेकं जगद्विजमाद्यं निरीहं निराकारमोङ्कारवेद्यं यतो जायते पालयते येन विश्वं तमीशं भजे लीयते यत्र विश्वं न भूमिर्न चापो न वह्निर्न वायुः न चाकाशमास्ते न तन्द्रा न निद्रा न तोष्णं न शीतं न देशो न वेशो न यस्यास्ति मूर्तिस्त्रिमूर्ति तमीडे अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां तुरीयं तमः पारमत्यन्तहीनं प्रपद्ये परं पावनं द्वैत्यहीनं नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोगगम्यं नमस्ते नमस्ते श्रुतिज्ञानगम्य प्रभो शूलपाणि विभो विश्वनाथ महादेव शम्भो महेश त्रिनेत्र शिवाकान्त शान्त स्मरारे पुरारे त्वदन्यो वरेण्यो न मान्यो न गण्य शम्भो महेश करुणामय शूलपाणे गौरीपते पशुपते पशुपाशनाशिन् काशीपते करुणया जगदेतदेक त्वं हंसि पासि विदधासि महेश्वरोऽसि त्वत्तो जगत् भवति देव भव स्मरारे त्वय्येव तिष्ठति जगन्मीड विश्वनाथ त्वय्येव गच्छति लयं जगदेतदीशं लिङ्गात्मके हर चराचर विश्वरूपिणीम् इति श्रीशङ्कराचार्यकृतम्।